नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीं कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। इदानीं कुमुदाक्षः बोर्ड पश्यति वा? बोर्ड पश्यामि, पश्यामि। नैव तस्य बृहत् करणीयं किल? It's small. What is it small? इदानीं पश्यति। पश्यामि, पश्यति। ओके। इदानीं दीनदयाद्रि कुतो वा तथा सूत्राणि दृष्ट्वा बिभेति। सूत्राणि दृष्ट्वा भयङ्गता। इदानीं इदानीं किं कुर्मः? इदानीम् एकवारम् अहं पठामि, भवन्तः पुस्तकं पश्यन्तु। Может, нам этот пустаком закрепить тоже как-то, который мы все время должны по шьянту? प्रतिदिनं तथैव करणीयं। पुस्तकं पश्यन्तु, यतः पठनम् आवश्यकं भवति। पश्यन्तु। ऐवण रुल् ऋक् एवों ऐ औच् ऐवरट लण् न्यमगणनं जभन् गडदश् जबगडदश् कपचटत चटतौ कपये शससर् हल् इति माहेश्वराणि सूत्राणि अनादिसंज्ञार्थानि येषाम् अन्त्यायितः मुखसहितनासिकया उच्चार्यमाणः वर्णः अनुनासिकसंज्ञः स्यात् तदित्थम् आ ई ऊरु येषां वर्णानां प्रत्येकम् 18 भेदाः नृवर्णस्य 12 तस्य दीर्घाभावात् ये चामपि 12 तेषां ह्रस्वाभावात् तुल्यास्य प्रयत्नं सवर्णम्। उपलब्धं वा? इदानीं पद्मावती इस् कंट्रोलिंग अन्ना यतः तत् नैव तत् पुस्तकं प्रदर्शयतु स्क्रीन मध्ये। Падмавати покажете или? Я сделаю, да, сейчас. One minute. Сейчас открою. Кришна. Еще. Так. А это что за книгу вы, Анна, прислали? Это, по-моему, не то, что... Не, это только сутры, а книгу та, которая... А я ее... Кришна. О, Господи. Не знаю, где она у меня есть. भवति वा न वा? भवति एकनिमेषम्। भवति एकनिमेषम्। अहं पठामि वा उत्तरत्र? अस्तु। О, все, нашла ее. हरे नमः। हरे नमः। О, Трivикрама. क्षम्यतां विलम्ब जाता। त्रिविक्रमदास तत् पुस्तकम् आवश्यकं। Видно, да? समीचीनं। Так, куда листать?
अहम् есть एतत् कर्तुं शक्नोमि किल 34-я страница, начинается Ач Сандхи. Да. 34-я PDF-ная, да, там 34, видите? 34, да. Мгм. एतत् न गच्छति वा मां प्रति इदानीं А, मम नास्ति। मम न भवति वा Бхавати. इदानीं न भवति नैव एतत् पश्यामि परन्तु स्क्राल् कर्तुं न शक्यते मम किमर्थम्? Падмавати скролл каришьети, тасья документасти, тасьяха. ओके इदानीं पूर्वं किञ्चित् पूर्वं गच्छतु अनन्तरं यत्र अहं पठामि तत् पश्यतु तत् समीचीनम् उश्च ऊकालो अलम् Хватит. Here. नैव तत्पूर्वं तुल्यास्य प्रयत्नं सवर्णं ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इत्येतद्वयं यस्येन तुल्यं तन्मितः सवर्णसंज्ञं स्यात् रुल्रुवर्णयोः मितः सावर्ण्यं वाच्यम् This. ओके अकुह विसर्जनीयानां कण्ठः इचेषानां तालो रुटिरशानां मूर्धा धृतलसानां दन्ताः उपोपज्ञानीयानाम् ओष्ठौ नमगणनानां नासिका च ये दयितोः कण्ठतालो ओदौतोः कण्ठोष्ठं वकारस्य दन्तोष्ठं जिह्वामूलीयस्य जिह्वामूलं नासिका अनुस्वारस्य यत्नोद्विदा आभ्यन्तरः बाह्यश्च ओके Okay. सावधानेन तत्पश्यन्तु अनन्तरं मनसि एव अहम् उच्चस्वरेण वदामि भवन्तः मनसि एव तस्य पठनं कुर्वन्तु अन्यथा न आगच्छति अतः प्रतिदिनं पठनम् आवश्यकम् अहं शीघ्रं पठामि तत् पश्यन्तु यत्नोद्विदा आभ्यन्तरः बाह्यश्च आद्यः पञ्चदा स्पृष्ट ईशत्पृष्ट ईषद्विवृत संवृतभेदात् उत्तरत्र गच्छतु पद्मावती उत्तरत्र Дальше читайте. Читать? बाह्यप्रयत्नस्तु एका तत्र स्पष्टं प्रयत्नं स्पर्शानाम् ईशस्पृष्टम् अन्तस्थानाम् ईषद्विवृतम् ऊष्मणां विवृतं स्वराणां ह्रस्वस्य वर्णस्य प्रयोगे संवृतं प्रक्रियादशायां तु विवृतमेव बाह्यप्रयत्नस्तु एकादशदा विवारः संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः उदात्तः अनुदात्तः सुरितश्चेति स्वरः खरो विवाराः श्वासाः अघोषाश्च हषः संवाराः नादाः घोषाश्च वर्गाणां प्रथमतृतीय पंचमाः यणश्च अल्पप्राणाः वर्गाणां द्वितीय चतुर्थौ शलश्च महाप्राणाः कादयो मावसानाः स्पर्शाः यणः अन्तस्थाः शलः ऊष्माणः अचः स्वराः ख ख इति कखाभ्यां प्राग् अर्धविसर्गसंसदृशः जिह्वामूलीयः फ फ इति पपाभ्यां प्राग् अर्धविसर्गसदृशः उपद्मानीयः अम् अः इत्यतः इति अचः परौ अचः परौ अनुस्वारविसर्गौ अनुदित्सवर्णस्य च प्रत्ययः प्रतीयते विधीयते इति प्रत्ययः अविधीयमानः अणु उदिच्य सवर्णस्य संज्ञा स्यात् अत्रैव अणुपरेण नकारेण पूचुटुतु एते उदितः तदेवम् अ इति अष्टादशानां संज्ञा तथा इकार उकारौ ऋकारः त्रिंशतः एवं ऋकारोऽपि ये च द्वादशानाम् अनुस्वार अनुनासिकानुनासिकभेदेन यबलाः द्विधाः तेन अनुनासिकाः ते द्वयोर्द्वयोर्संज्ञाः परस्सन्निकर्षः संहिता
वर्णानाम् अतिशयितः सन्निधिः सन्निधा न स्यात् हलोऽनन्तरः संयोगः अच्भिः अव्यवहिताः हलः संयोगसंज्ञाः स्युः सुप्तिङन्तं पदं सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति संज्ञाप्रकरणम् अनन्तरम् इको यणचि इको यणचि इकस्थाने यण स्यात् अचि संहितायां विषये सुधी अत्र पश्यतु अत्र इकस्थाने यण स्यात् अनन्तरम् अचि अचि इत्यस्य अर्थः कः अचि नाम अच् यदा परे भवति तदा इदानीम् इकः यण् भवति इत्यर्थः ओके हू इज ट्रांसलेटिंग नाउ टू द रष्या विक्रमदास अचि मीन्स अचि शब्दः भवद्भिः सर्वैः राम शब्दः प्रथमतः कंठस्थीकरणीयः रामः रामो रामाः हे रामो हे रामाः रामं रामो रामान् रामेण रामाभ्यां रामैः रामाय रामाभ्यां रामेभ्यः रामात् रामाभ्यां रामेभ्यः रामस्य रामयोः रामाणां रामे रामयोः रामेषु. This Ram Shabda is having 7 cases. Pratama, Dvitiya, Tritiya, Chaturthi, Panchami, Shashti, Saptami and Sambodhana Vibhakti. So all of you should by heart this Ram Shabda. Okay, then only we will know what is achi. Achi means what? Achi means that word achi is in Saptami Vibhakti. Okay, achi means in achi locus. It indicates the locus. In achi अर्थात अचि इति यत्र सप्तमी विभक्त्यन्तेन निर्देशो भवति तत्र परे इति ज्ञानं भवेत्. पद्मावती, डू यू अंडरस्टूड? Not sure. अचि इति युक्ते त्रिविक्रमदासः अचि इत्युक्ते अचि परे इत्यर्थः. यदा यदा सप्तमी विभक्ति प्रयोगः क्रियते तर्हि तत् परे विद्यमाने सति इति अर्थः भवति. ओके, अतः अत्र इकः स्थाने यण स्यात् अचि इति वर्तते. अचि नाम अचि परे विद्यमाने सति. अनन्तरं किं संहितायां विषये इति वर्तते. What is the meaning of samhita? Samhita means parasannikarsha samhita iti sutram purvam agatam. Okay? Paraha sannikarshaha samhita varnanam atishayitaha sannidhi samhita samgnasyat. Yada varnanam parasparam samipyam bhavati tarihi तेषां वर्णानां मध्ये संहिता वर्तते इति ज्ञायते. Ахам кинчит водами, анувадом. Вадату. Да, то есть это говорилось, что ачи, да, это саптами бхакти, то есть при условии, если есть ачи, да, то происходит следующая операция сантхи. Потом Ачарья сказал, то, что мы должны знать, как склоняется, подобно тому, как склоняется Рама, Рамаха, Рамау, Рама и так далее. Склонение. То есть таким образом мы понимаем, что Ачи это в саптами стоит. Вот. Потом он сказал про самхитаям, да, то есть Сьят Ачи самхитаям. То есть самхита это парансанникаршаха. Это то, что было в предыдущих сутрах в Самге. Вот. Санникарша это значит близость, непосредственная
когда находится рядом. Вот. संहितायां विषये इत्यस्य अर्थः कः? Самхитаям, самипьям. Yes. In the event of euphonic collision, okay, and that means samipyam varnanam prati avashyakam. Idanim rupa siddhihi sudhi plus upasyaha iti sthite. Okay, sudhi plus upasyaha. Sudhi ityatra antyavarnaha ईकारः. सुधि इत्यत्र किं वर्तते? सुध प्लस ई, सुधी, ईकारः वर्तते. इकारः इक् भवति, ईकारोपि इक् भवति. यतः त्रिविक्रमदास पूर्वम् अस्माभिः उक्तम् अ इ उ एतेषां वर्णानाम् अष्टादश संज्ञा इति. अष्टादशानां संज्ञा भवति इति. अतः इकारः स्वीकरणीयः, ई तदपि स्वीकरणीयम्. एवञ्च सुधी इत्यत्र ईकारः वर्तते. उपास्यः इत्यत्र उ इति उकारः वर्तते. उकारः अच् मध्ये वर्तते. अच् नाम किम्? अ इ उ ऋ ऋ ए ओ ऐ औ. अतः अच् मध्ये उकारोऽपि वर्तते. अतः सिधी प्लस उपास्यः इति स्थिते अत्र यण् भवति. यण् कस्य भवति? ईकारस्य यण् भवति. एवञ्च ईकारः गच्छति, यकारः आगच्छति. सुध प्लस य प्लस उपास्यः, यु प्लस उ यु, सुध प्लस यु सुद्युपास्यः इति रूपं सिद्ध्यति. ओके, वदतु, एकवारं वदतु भवान्. अहम् अत्र प्रदर्शयामि कथम् इति. Ну, понятно вообще, думаю. Не, вообще не понятно. Но все то же самое, что и раньше было, то есть, что, соответственно... Разъясните, пожалуйста, чуть-чуть. Ну, ничего нового не было сказано. Все то же самое, что и было в предыдущем занятии, что касательно того, как рупа сидхи, как мы получаем эту форму, да, что, опять же, икага – это, соответственно, с пратяхара и у-ры-лры в нее входит. Вот. Ян, когда идет ачи, то есть при условии, что есть ачи, все гласные, да, то у нас также пратяхара ян, я, вара, ла. Вот. И когда идет ачи, то икага заменяется на ян. То есть, соответственно, и, у, в, ры, р, лры, л. Вот. Таким образом, получаем на месте суд и заменяется на й, вставляется й, да, и добавляется, соответственно, к у. Получается суддюпасья. Yes. इदानीम् अत्र पठामि सूत्रे इको यणचि इकस्थाने यणः स्यात् अचि संहितायां विषये इति वर्तते. सुधी प्लस उपास्यः इति स्थिते इदानीं किम् अभवत्? सुधी प्लस उपास्यः. बोर्ड प्रदर्शयति. Ага, я думаю, что лучше эту окно надо, чтобы открыть. Эту штуку закрыть. Доску открыть. Да. Как это делать? Так. Вот так просто. Угу. Окей. Иданим. То есть мы сейчас занимаемся исключительно сутрами из Сангхи, я так понимаю, правильно? Угу. Ik means ikaraha.
इक् मीन्स् इ उ रु लृ इक् भवति अतः अत्र इकारः अत्र वर्तते इदानीं न केवलं ह्रस्व इकारः दीर्घ इकारोऽपि भवति अतः इ अचि इति वर्तते व्हाट इज द मीनिंग ऑफ अचि अचि मीन्स अचि परे अचि मीन्स अच परे अचि परे इत्यर्थः अत्र अचि वर्तते इक् अत्र वर्तते इकः स्थाने यण स्यात् एतत् स्थाने किं भवति यण भवति यण मीन्स् किं यु आगच्छति सुधु प्लस यु सुद्यु प्लस यु सुद्यु ओके त्रिविक्रमः आम् आम् एतत् वदतु सुद्युपास्यः इत्यस्य अर्थः कः सुधी इत्युक्ते पंडितः आम् आम् बुद्धिमान् श्रीकृष्णः वर्तते श्रीकृष्णः सुधीभिः अत्र विग्रहवाक्यम् अन्यत् सन्धिः अन्यत् विग्रहवाक्यम् अन्यत् अत्र सन्धिः प्रदर्श्यते विग्रहवाक्यं किं सुधीभिः उपास्यः सुद्युपास्यः बहुव्रीहि समासः नैव षष्ठी तृतीया तत्पुरुषः किं तृतीया तत्पुरुषः सुधीभिः उपास्यः सुधीभिः नाम पंडितैः उपास्यः वर्तते कः कृष्णः अतः सुद्युपास्यः तत् इदानीम् अनावश्यकम् अस्माकं it is not now it is not acceptable now that is not our point अत्र पुनः केवलं संधिः क्रियते सुधी प्लस उपास्यः सुद्युपास्यः ओके इदानीं व्रजरेणुदासः पुनः एकम् उदाहरणं वदतु एतादृशं पद्मावती whatever it may be like this only you have to give one example for me new whatever in the book you will get so many in the Bhagavata also now you chant that Gopi Gita also you will get there also there are so many sandhis किम गोपी गीतायाः प्रारम्भः कः पद्मावती स्टार्ट करोतु स्टार्टिंग किम गोपी गीतायाः गोपी गीता न श्रीमद् भागवतम Canto 1 chapter 5 11 श्लोक इदानीं नैव हरे नमः Namani anantasya, namani anantasya. Okay. But here, if you are giving an example, that example should known by all. Okay, that's why I am giving. You see here, the first shloka itself only in the Bhagavata. Okay. Janmadyasya yatonmayat. Okay. Here, what is how the padacheda is? Here. Janma adi. Yes. Yes. Yeah. Tadumasti idani. Janmadi plus asya. Okay. Atra ik vartate. Ik vartate. Ikaraha vartate. Ikaha ach pare vartate. Okay.
अच् परे वर्तते अतः किं भवति इकारस्य स्थाने यण् भवति यकारः भवति यकारः मीन्स् यु आगच्छति यु प्लस् आ विल् बिकम् या ओके जन्माद्यस्य दु इति दि इत्यत्र इकारः गच्छति किम् अवशिष्यते दु ओके अनन्तरं किम् अभूत् जन्माद् यस्य okay here we will write in this form त्रिविक्रमदासः अर्थज्ञानम् अभूत् वा आमाम् इदानीं वदतु इदानीं भवान् एव वर्णयतु इदानीं समन्वयं करोतु किं किं नैव सर्वत्रापि इदम् उदाहरणं भवति इको यनचि इति सूत्रं भवति उदाहरणं इदम् उदाहरणम् अस्तु उदाहरणे सूत्रस्य समन्वयः करणीयः ओके कथं समन्वयः अहं वदामि इको यनचि इकस्थाने यण स्यात् अचि संहितायां विषये इति वृत्तिः वर्तते इकस्थाने जन्माद्यस्य इति उदाहरणम् अत्र इक् वर्तते अत्र जन्मादि इत्यत्र इक् वर्तते इकः स्थाने यण स्यात् यकारः आगच्छति कदा अचि उत्तरत्र अस्य इत्यत्र अकारः वर्तते ह्रस्व अकारः अयं ह्रस्व अकारः अचि मध्ये वर्तते अतः अच् परे वर्तते संहितायां विषये इति वर्तते संहिता नाम वर्णानां सामीप्यम् अत्र अनयोः वर्णयोः सामीप्यं वर्तते अतः सन्धिः भवति कुतः एतदुच्यते इदानीं पश्यतु जन्माद्यस्य यतो इति अत्र पश्यतु यतो अन्वयात् ओके अभूत् वा इदानीं पश्यतु जन्मादि तत्र इकारः वर्तते किल वर्तते इकारस्य यकारः भवति अन्वयात् इत्यत्र अकारः अच् वर्तते किल वर्तते अतः अच् परे वर्तते इकारस्य अच् परे वर्तते एवञ्च अस्य जन्मादि इत्यस्य अन्वयाद् इत्यत्र सन्धिः न भवति जन्माद्यन्वयात् इति कुतः सन्धिः न भवति why it not take sandhi here because what is your explanation if there is a ik here and in the front of this ik if there is a ach there then for this ik we have to put yakara okay here is ik and here is ach so why here ik yen अत्र एतदपेक्षया यण अत्र न भवति कुतः संहितायां विषये इति उक्तम् अत्र संहिता न भवति अन्वयात् इति अकारस्य अस्य इकारस्य च संहिता नास्ति सामीप्यं नास्ति वर्णानां सामीप्यं नास्ति अतः जन्माद्यन्वयात् इति सन्धिः न भवति सन्धिः कथं भवति इदानीं अत्र पश्यतु जन्मादि अस्य इति वर्तते अत्र अकारः अचि वर्तते अत्र इक् वर्तते इक् यण भवति अनयोर्मध्ये इकारस्य अकारस्य च मध्ये संहिता वर्तते संहिता नाम सामीप्यं वर्तते वर्णानाम् अतः
जन्माद्यस्य अत्रैव सन्धिः भवति येनं शब्दं स्वीकृत्य अस्य अस्य च सन्धिः न भवति अतः संहितायां विषये इति उक्तम् ज्ञातं वा आम् पद्मावती ज्ञातं वा Там, там. वदतु То есть сандхи происходит только между соседними словами, если нету вот этой самипьи. Или как? Варна самипьям должно быть, да. Да. То есть это значение вот этого слова самипья. Рядом, самипом, рядом, то, что непосредственно близко находится. Санидхи, самипьям, санидхи, синонимы. यद्यपि अकारः वर्तते अन्वयात् इत्यत्र अच् वर्तते इकः परे अच् वर्तते परन्तु अस्य अस्य च सन्धिः न भवति कुतः न भवति संहिता नास्ति संहिता नाम किं वर्णानां सामीप्यम् अत्र बहवः वर्णाः अत्र सन्ति अतः सामीप्यं नास्ति दीनदयाद्रि अभूत् वा अर्थज्ञानम् अभूत् वा ज्ञातं चेत् वद They have to be next to each other. They have to be close. Yes, we have to be close means मध्ये अन्येषां वर्णानाम् अवकाशः न भवेत्. Okay? इदानीं give me the another example. जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्थेष्वभिघ्नस्वराट्. इदानीम् अर्थेषु अभिज्ञा. Very good. इदानीं next we are going to the next. Okay? That like this only for yakara only give another example. जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्म हृदय आदिकवये मुह्यन्तीयं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि. अनन्तरं धर्मः प्रोज्झितकैतवोत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनं. श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते तत्क्षणात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुविभावुका. नास्ति अत्र कुत्रापि यकारः न आगच्छति यण न भवति. इदानीं हृदि अवरुध्यते. वेरी गुड. हृद्यवरुध्यते. वेरी गुड. हरे नमः. पद्मावती वेरी फाइन. यस कम ऑन. हृदि प्लस अवरुध्यते. अत्र पश्यतु. इदानीम् अत्र हृदि इति इकारः वर्तते. इक् वर्तते. इकः यणस्य इकारः वर्तते. हृदि इत्यत्र इकारः गच्छति यण भवति. यण मीन्स् यु भवति not yakarah because we already told in the previous what हल मध्ये अकारः उच्चारणार्थः इति. अतः ह क ख ग ग ङ इत्यत्र सर्वत्रापि अकारः उच्चारणार्थः केवलम्. otherwise it is very giving trouble to spell those words. Ka kha ga ga nga. Okay? Ku ku gu gu ngu chu chu ju ju nu ऐसा बोलना चाहिए. एवं वक्तव्यं भवति. अतः किं भवति तत्र उच्चारण सौकर्यार्थं तत्र अकारः प्लश्लिष्टः अकारः निक्षिप्तः. अतः किं भवति हृदि इत्यत्र इकारः वर्तते. इकारस्य यकारः भवति. कुतः अग्रे अकारः अचु वर्तते. हृदि प्लस अ यु प्लस या भवति. हृदि इत्यत्र हृदु आगच्छतं.
हृदु या हृद्या हृद्यवरुध्यते fine okay fine we will leave it okay व्रजरेणुदासः ज्ञातं वा Да, ज्ञातम्. ज्ञातम् अनन्तरम् उत्तरत्र गच्छामः हृद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषभिः तक्षणः इदानीम् एतत् निष्कासयामि У меня вопрос. Я так и не поняла, что значит дальняя гласная, что значит близкая гласная. Каким образом дальняя вообще может вступать в сандхи, если она дальняя, по логике? Она дальняя остается, но у нее нет сандхи. Если она не приближается к и или какой-то другой гласной, у нее не может быть сандхи, если она дальняя. Тогда в чем логика? Ну, правильно, вот поэтому не может быть сандхи. किं वदति सा Ну так это априори как бы нелогично вроде. Ну, это просто, чтобы было понятно, как бы ложный пример, так сказать. Чтобы понятно было, что здесь только играет речь близость. Наверное, вы можете говорить либо по-английски, либо переписываться, а то это смущает учителя. Вы что-то обсуждаете? इदानीं पश्यतु अन्यत् सरलम् उदाहरणम् एतत् ओके इति प्लस अत्र what happens दीनदयाद्रि Yatra. very fine okay what इत्यत्र give me another example Vrajavanita Dasi one example Q example. oh come on What? give it now I will take to my home okay give I don't know. I didn't think about it yet. Gopi Uchuhu. Gopi Uchuhu. Very good, very good, very good. Very fine. Who told? Кумудаksha. Very good. Hey. Correct. Tatra punaha tatra sandhi nasti yadyapi. Okay? Tatra gopyaha uchuhu iti vartate. दासी शब्दः वर्तते दासी दास्यौ दास्यः गोपी गोप्यौ गोप्यः so in gopyah that is the bahuvachana of gopi shabda that's all if you want to say here you can say like this gopi plus uvacha One gopi said. Okay. Idanim gopi plus uvacha, this is just like Sudyapasya. Gopi uvacha, gopyuvacha, ikaraha gacchati, ikaraha iti gacchati, ikaraha gacchati, gopu iti agatam. Ikarasya yakaraha gacchati. Gopu plus u plus uvacha. Then Gopyuvacha, it is okay. Okay? Idanim, samichinamasti. Anantaram, punaha uttaratra gacchamaha, anyata na bhavati. Sarvesham arthajnanam abhuti iti aham janami. Shvaha mastu, parashvaha, Girirani, Deenadayadri, Anna, and all of you, you have to give me 4 examples for 4 letters. Ya, va, ra, la. Okay? It may be same or not. Don't think about it. And you have to find 4. Okay. Here, and the second one. Ikaraha, ukara, ukarasya. Yana means E, U, R, R. Ik. Etat what? This is ik. Ikstane kim bhavati? Yana bhavati.
N means what? Ya, va, ra, la. So, एतदभूत् इदानीम् एतदभूत् इदानीम् एतत् कुत्र अस्ति अहं वदामि ओके इदानीं शुभा प्लस उदयः तन्मास्तु इदानीं यण् सन्धेः उदाहरणं उकारान्तशब्दः कोऽपि शब्दः भवतु वदतु एव वेरी गुड वेरी फाइन वदतु वदतु मीन्स व्हाट tell lot lakara yes वदतु वदतात् वदतां वदन्तु okay it is lot lakara the verb vadati it is in lat lakara vadatu it is in lot lakara vadatu means to tell please tell give it gives the order it is in the order आज्ञार्थकः order वदतु वदतु इति order अपि वर्तते प्रार्थना अपि वर्तते okay because in the first person how can you give order in the first person this is the third person in the first person तत्र प्रार्थनायाम okay वदतु वदतु then what अस्य तात्पर्यं किम् अत्र इदानीं वदतु अत्र मीन्स अस्मिन् विषये वदतु ओके वदतु प्लस अत्र वदत्वत्र उकारः आगच्छति वकारः आगच्छति उ आगच्छति वदतु इति वर्तते वदतु वु प्लस अत्र वद त्वत्र okay another I told which is already given in the book madhu plus arihi मध्वरिहि उकारः गच्छति वु इति आगच्छति वु प्लस आ भवति अनन्तरं दु अत्र वर्तते मधुवु अरि अरिहि मध्वरिहि कः कृष्णः कः कृष्णः मधुनामक दैत्यस्य अरिहि शत्रुः वर्तते कृष्णः मधुकैटभद्वित् अतः मध्वरिः कृष्णः अनन्तरम् एतदेव इदानीं जन्माद्यस्य इतः अस्मिन् श्लोके जन्म वदतु पद्मावती जन्माद्यस्य वदतु शीघ्रं जन्माद्यस्य इतरतश् अर्थेषु объединя сварат. Итараташу артхешу. जन्माद्यस्य यतो अन्वयात् इतरतश्च अर्थेषु अभिज्ञः अर्थेषु अत्र उकारः वर्तते उकारः इक् भवति एवं विवरणं करणीयं सूत्रसमन्वयो नाम एतदेव अर्थेषु अभिज्ञः इति वर्तते अत्र
इक् वर्तते इक् नाम इ उ ऋ लृ एते वर्णाः इक् मध्ये पतन्ति अत्र इक् नाम उकारः उकारस्य यण भवति यण नाम सवर्णसंज्ञः वर्तते अतः उकारस्य यकारः न भवति यण नाम रकारः न भवति लकारः न भवति किन्तु वकारः एव भवति उकारस्य वकारः कुतः कुतः पद्मावती सवर्ण सवर्णं कथम् अस्ति वदतु I have to find it. अतः तद् आवश्यकं भवति किम् आवश्यकं भवति अकुह विसर्जनीयानां कण्ठः इचु यशानां तालु ऋटुरषाणां मूर्धा लृत् लसानां दन्तः इति वर्तते ओके अकुह विसर्जनीयानां कण्ठः इचु यशानां तालु ऋटुरषाणां मूर्धा लृत् लसानां दन्ताः एदैतोः कण्ठतालु ओदौतोः कण्ठोष्टं वकारस्य दन्तोष्टं तत्र वकारः आगच्छति स्थानसाम्यं वर्तते उकारस्य तथा कस्य वकारस्य च स्थानं दन्तोष्टं स्थानं भवति अतः अर्थेषु इत्यत्र उकारः गच्छति वकारः आगच्छति वू भवति वू प्लस अभूत् अर्थेषु इति वर्तते अर्थेषु अर्थेषु उकारः गच्छति एतदवत् अर्थेषु वू अर्थेष्वभिघ्नः पदच्छेदं कथम् अर्थेषु अभिघ्नः अर्थेष्वभिघ्नः ज्ञातं वा अतः पदच्छेदः अतः अस्माभिः एवं क्रियते अर्थेषु अभिघ्नः व्हाट इज द मीनिंग ऑफ अर्थेषु अभिघ्नः अर्थेषु सर्वेषु पदार्थेषु अयम् अभिघ्नः पंडितः ओके अर्थेष्वभिघ्नस्वराट् इति वर्तते अर्थेषु प्लस अभिघ्नः अर्थेष्वभिघ्नः समीचीनम् अनन्तरम् अन्यद् उदाहरणम् इदानीं त्रिविक्रमदासः वदतु कथं विवरणं करणीयम् इति शीघ्रं अर्थेषु अभिज्ञ अस्य विवरणम् एवम् अत्र सूत्रस्य समन्वयः अस्तु प्रयासं करोमि अर्थेषु अत्र उकारः अस्ति करेक्ट् अग्रे अभिज्ञः अभिज्ञः इत्युक्ते आच् अस्ति वर्तते आम् अकारः वर्तते यः आच् प्रत्याहारे अपि विद्यते तर्हि इको यनचि सूत्रं गृहीत्वा पश्यामः चेत् तर्हि ईकः अस्ति प्रत्याहारः इ ऊरि लृ तत्र उकारः अस्मिन् प्रत्याहारे अस्ति उकारः सवर्ण्यम् उकारस्य सवर्ण्यं वकारः अस्ति अतएव सूत्रम् अनुसरेण उकारः वकारं प्राप्यते अतएव अर्थेष्वभिज्ञः भवति इति इदानीम् एतत् न उक्तं त्वया ओहो
उकारस्य कः भवति? उकारस्य इक् इक् उकारस्य वकारः भवति। आम् कुतः? दासी कुतः? परस्य वकार भवति। उकारस्य वकारः भवति। कुतः भवति? यकारः न भवति। एवं किल? उकारस्य यकारः न भवति, उकारस्य वकारः भवति। कुतः? वर्णसामान्यतां नैव, सवर्णसंज्ञा वर्तते। किं? Уподманение सवर्णसंज्ञा। вакарस्य дантуштхам. करेक्ट्। पद्मावती कुत्र अस्ति? पद्मावती, Ам इदानीम् अस्य वदतु। इदानीम् उकारस्य किम्? оштхам. एवं वदामि। उकारस्य तथा वकारस्य सवर्णसंज्ञा वर्तते। सवर्णसंज्ञा कुतः वर्तते? सवर्णसंज्ञायाः कुतः वर्तते? अत्र उकारस्य तथा वकारस्य च स्थानसाम्यं वर्तते। कस्मिन् स्थाने उकारः उत्पन्नः, कस्मिन् स्थाने वकारः उत्पन्नः? उपूपद्मानीयानाम् ओष्ठौ इति वर्तते। उकारस्य ओष्ठस्थाने उकारस्य ओष्ठम् इति वर्तते। अनन्तरं वकारस्य दन्तोष्ठम् इति लिखितम्। एवञ्च ओष्ठस्थानं वकारस्य वर्तते। एवञ्च उकारस्य तथा वकारस्य स्थानसाम्यं वर्तते। अतः उकारस्य वकारस्य च सवर्णसंज्ञा वर्तते। अतः अर्थेषु इत्यत्र उकारस्य यकारः न भवति, वकारः एव भवति। एवञ्च अर्थेष्वभिज्ञः। ज्ञातं वा? पुनः अन्यदुदाहरणं। व्रजरेणदासः कुमुदाक्षः अन्यदुदाहरणं किम्? अर्थेष्वभिज्ञस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजोवारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा। हरि ओम। हरि ओम। नमस्कार। В этих стихах ближайших. ಆಯ್ತು, ನಾನು ಇವತ್ತು ನೋಡ್ಬಿಟ್ಟು ನಾಳೆ ನಾಡಿದ್ದು ಮಾಡೋಣ. ನಾಳೆ ಮಾಡೋಣ. Вот как-то так и изучают санскрит. ಇನ್ನು ಇದೆ, ದಿನ ಇದೆ. ಇನ್ನು ಕೃಷ್ಣ ಪಕ್ಷ ಇದೆ. Мне кажется, Сурашачарья Прабху, ну, как бы, может, он думает, что мы совсем ничего не понимаем. Вот. А в принципе же понятны какие-то вещи. Потому что он, мне кажется, нам из раза в раз все объясняет, думает, что мы опять ничего не понимаем. Он нам еще раз объясняет. Конечно, и тормозимся. Из-за этого очень долго одно и то же. अर्थेषु अभिज्ञः स्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यं सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। अनन्तरं किं कुत्र वर्तते? गोपीगीतायाम् अस्ति वा? यत् ज्ञातं तद् वदतु। नत्वा Я не знаю. Не могу. Ким удахаранам ачарья? Рикарантам. नैव उकारस्य Укарася. अन्यत् उदाहरणं। Суну. Сунуху. Асту. Или асти. Адхава асти. सूनु प्लस आगतः। Агата. ओके। सूनु इत्यत्र सूनुः नाम सूनुः इत्यस्य अर्थः कः? Утром. यस। सूनु प्लस आगतः सून्वागतः।
Okay. Then next, give me for look. Guru Aichhat. Naiva naiva boho. Ri. Guru plus Aichat. Guru Aichhat. Guru Vaichat. Okay. Bhavati. Parantu प्रयोगः न क्रियते तावदेव. ओके. तर्हि गुरु एषा. Yes, correct. Guru Ashtaka. Correct. Guru plus ashramah, gurvashramah. Okay. Gurvashramah. Gurvashramah इत्यस्य अर्थः कः? अयं गुरोः आश्रमः वर्तते. तत्र वाक्यकरणकाले किं वर्तते? चित्रं कुत्र अस्ति? गुरुवाश्रमस्य समीपे मम आश्रमः वर्तते. ओके. गुरुवाश्रमः. ओके. भवति तद् भवति सर्वं भवति. एतद् वदति इदानीं ऋकारस्य ऋकारः. मया उक्तं दातृ. इदानीं किं करणीयं? ऋकारान्तशब्दः ग्रहणीयः. मातृ, पितृ, दातृ, भोक्तृ एतादृश शब्दाः. ओके. पितृ, मातृ, धातृ, दातृ वर्तते. दातृ अंशः. ऋकारः. ऋकारस्य किं भवति? गच्छति. रकारः भवति. हाफ् भवति प्लस् अंशः भवति. आवर्तते. दातृ इत्यत्र एतद् यदि गच्छति तर्हि किम् अवशिष्यते? धातु प्लस् ऋ प्लस् आ. तु प्लस् ऋ प्लस् आ किं भवति? रा भवति. तु प्लस् ऋ किं भवति? त्रा भवति. दात् अंशः इति वर्तते. दात्रंशः. अन्यद् उदाहरणं वदतु कुमुदाक्षः. दीनदयाद्रि उदाहरणं वदतु अन्यत्. Anya, example, Yes. Pitriamshah. Very good. Very fine. You have to take the word which ends with ru. Okay. Datru, pitru, matru. Tadva. Okay. But there should be ach in front of that one. Okay. Pitramshaha. Pitru. Amshaha mastu. Anyat vadatu. Ava. Adesha. Very good. Very fine. Pitra adeshaha. Pitru plus adeshaha. ऋकारः गच्छति. किं भवति? ऋ प्लस आ रादेशः भवति. ओके. ऋ आगतं. ऋ प्लस आ रादेशः अभवत्. पितृ इत्यत्र पितृ आदेशः रादेशः इति. अनन्तरं मम पित्रादेशः वर्तते. अहं कापीं न पिबामि. कुतः न पिबति? मम पित्रादेशः वर्तते. अहं मांसं न खादयामि. मम पित्रादेशः वर्तते. गुरोः आदेशः किं भवति? गुर्वादेशः. गुरु प्लस आदेशः. उकारस्य वकारः गुर्वादेशः भवति. Then okay. This is end. Next one. Rule.
again we have to say the ru ends the shabdas which ends with lr. Okay? What is the... But this type of words are very less. अतः किमुच्य अत्र किं लिखितम् अस्ति? दृ प्लस आकृतिः. दृ इत्यस्य एतद् दृ गतं किं भवति? लु भवति. लु प्लस आकृतिः. आकृतिः. आकृतिः means what? Rupam. Yes, very fine. Lu plus akritihi lakritihi. इदानीं किं करणीयं? लृकारान्त शब्दः अन्वेषणीयः. शदलृ विशरण गत्यवसाधनेषु इति धातुः वर्तते इदानीं. ओके, शदलृ. शदलृ प्लस आकृतिः शदलराकृतिः. शदलृ आकृतिः शदलाकृतिः इति भवति. तद्वदेव, परन्तु शब्दाः अतीव न्यूनाः. ओके, now it is end. This is end sutra. You please go through your books now. स्थाने अंत तस्मिन् नीति निर्दिष्टे पूर्वस्य सूत्रस्य वृत्तिः बहु कठिना वर्तते. ओके, सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम् इति लिखितम्. अस्य अर्थः कः? अस्य अर्थः कः? तस्मिन्निति निर्दिष्टे पूर्वस्य सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम्. अर्थात् यदा सप्तमी निर्देशः यत्र भवति तत् परे भवितव्यम्. दट इज द मीनिंग. ओके, अतः इकोयनचि इत्यत्र अचि इति वर्तते. सप्तमी निर्देशः वर्तते अचि इति. अतः अस्य अर्थः कः? अचि परे इति अर्थः. तावदेव. तस्य अर्थः पुनः एवं लिखितं. सप्तमी निर्देशेन विधीयमानं कार्यम् अचि इति सप्तमी निर्देशेन कार्यं विहितम् अस्ति. अतः सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम्. अर्थात् तत् परे भवितव्यम् इत्यर्थः. अतः अचि, यदि अहम् अचि इति विहाय अलि इति वदामि, अलि अलि इत्यस्य अर्थः कः? अल् परे इत्यर्थः भवति. अचि नाम अच् परे इत्यर्थः भवति. ओके, अकि, अकि नाम बिफोर अक् परे, अक् परे. ओके, अक् यदा परं भवति तदानीम् अनन्तरं. एवम्. अनन्तरं अनन्तरम् उत्तरत्र किं सूत्रम् अस्ति? सप्तमी अनन्तरं स्थाने अंतरतमः. Yes, स्थाने अंतरतमः. That is the next sutra. स्थाने अंतरतमः प्रसंगे सति सदृशतमः आदेशस्य. ओके, स्थाने अंतरतमः. स्थाने अंतरतमः नाम उभयोः स्थानम् एकमेव भवेत्. ज्ञातं वा? प्रसंगे सति सदृशतमः आदेशः स्यात्. इदानीम् इकारस्य यकारः कुतः भवति इति प्रश्नस्य इदं सूत्रम् उत्तरं ददाति. ज्ञातं वा? त्रिविक्रमः, Переведите, пожалуйста. एतद् उत्तरं ददाति. इदानीं प्रसंगे सति सदृशतमः आदेशः स्यात्.
यः सदृशः भवति तस्य सः एव आदेशः अत्र भवति। इदानीम् इकारस्य यकारः कुतः आगच्छति? इकारस्य यकारस्य च सादृश्यं वर्तते। सावर्ण्यं सादृश्यं both are equal, both are same. ओके, अतः सुधुयु उपास्यः इति जाते इति लिखितं। सुधी उपास्यः इति आसीत्, इकारस्य यकारः आगतः, सुधुयु उपास्यः इति सम्पन्नम्। अनचि च अचपरस्य यरः द्वे वास्तः नत्वचि इति धकारस्य द्वित्वेन सुधुधुयु उपास्य इति जाते। अचपरस्य यरः द्वे वास्तः नत्वचि इति धकारस्य द्वित्वेन सुधुधुयु उपास्य इति जाते। झलां जशु जशि स्पष्टम् इति पूर्वधकारस्य दकारः आगच्छति, सुध्युपास्यः भवति। Acharya, etani agrimassutrani vidhi niyamasutrani va? नैव, सर्वाण्यपि सूत्राणि एतस्य रूपस्य सिद्ध्यर्थम् अत्यन्तम् आवश्यकानि। अतः क्रमशः तेषां सूत्राणां लेखनं कृतम्। ओके, इदानीं मया किं प्रदर्शितं भवताम्? इदानीं पश्यतु, मया किम् उक्तम्? ओके, परन्तु सुध्युपास्यः इत्यत्र एवं न एवं भवति इति उच्यते। Kena sutrena? अत्रैव वर्तते सूत्रम्। Аначича. अनचिचा इति वर्तते। अनचिचा इति सूत्रस्य अर्थः कः? ओके, अनचिच अचपरस्य यरः द्वे वास्तः न तु अचि इति वर्तते। अचपरस्य यरः इदानीं टाइम अभूत् 1:43 अभूत् इदानीं। ओके, इदानीम् अन्यः पाठः मम वर्तते। 2 o'clock मध्ये अन्यः पाठः भवति, अतः अत्रैव स्थापयामि। पुनः यदि सायङ्काले एतदेव कर्तुम् इति शक्यते तर्हि कर्तुं शक्यते, अथवा सायङ्काले गीता, अनन्तरं श्वः नास्ति, परश्वः। ओके, परश्वः कुर्मः। एतस्य पठनं कुर्वन्तु, कण्ठस्थीकरणम् आवश्यकं सूत्राणाम्। अनचि च अचपरस्य यरः द्वे वास्तः न त्वचि इति धकारस्य द्वित्वेन सुधुधुयु उपास्य इति जाते। झलां झचि झचि स्पष्टम् इति पूर्वधकारस्य दकारः संयोगान्तस्य लोपः। संयोगान्तं यत्पदं तदन्तस्य लोपः स्यात्। अलोन्त्यस्य षष्ठी निर्दिष्टः अन्त्यस्य अलः आदेशः स्यात् इति यलोपे प्राप्ते यणः प्रच्छेदो वाच्यः। सुध्युपास्यः मध्वरिः दात्रंशः लाकृतिः। एतावत्पर्यन्तम् आवश्यकम्। एकस्य रूपस्य सिद्ध्यर्थम् एतानि सूत्राणि आवश्यकानि। ज्ञातं वा? Переводите. हरे नमः। Читайте сутры, учите, что переводите. Харе намага. हरे नमः। Дhanьявада. धन्यवादः आचार्याजी। Haraye Namaha.